हरि ओम् नमः सर्वेभ्यः। अद्य विजयदशमी कक्षार्थं भवतां सर्वेषां स्वागतम्। विजयदशमी महोत्सवस्य शुभकामनाः। अस्मिन् शुभसन्दर्भे विशेषतया एकवारं विशेष अभ्यासं वयम् एकवारं कुर्मः इति अयं प्रयत्नः वर्तते। अस्मिन् सन्दर्भे अहम् एकं स्मारयितुम् इच्छामि। वयं सर्वे अपि ज्ञानप्रापणार्थमेव वयं स्मः। तज्ज्ञानं तु विश्वज्ञानं वा भवतु, लौकिकज्ञानं वा भवतु, दैवज्ञानं वा भवतु, ब्रह्मज्ञानं वा भवतु, यत्किमपि वा ज्ञानं भवतु, आधारं भवति संस्कृत अध्ययनमिति। अतः अस्मिन् मार्गे भाषाप्रवेशप्रथमभागद्वारा संस्कृत अध्ययनमार्गे वयं सर्वे अपि स्मः। अस्य अध्ययनस्य निर्विघ्नतया सम्पूर्णज्ञानप्रापणार्थम् अस्मिन् शुभसन्दर्भे वयं देवीं परमात्मानं च वयं प्रार्थयामहे। तथैव यदि वयं पश्यामः, संस्कृत अध्ययनम् इत्युक्ते संस्कृतभाषायाः पठनम् इति। यदि भाषा इति वदामः, न केवलं पठनार्थं वा लेखनार्थं वा भवति, तस्मात् अधिकं भवति ज्ञानप्रापणार्थं। परन्तु भाषा इति वदामश्चेत् तत् केवलं यदि सम्भाषणाय यदि वयं प्रयुज्महे तदा एव तस्य प्रयोजनम् अथवा अध्ययनस्य वर्धनं च भवति। अतः यदि एतावत्पर्यन्तं वयं पुस्तकाभ्यासं नो चेत् मौखिक अभ्यासमेव वयं कृतवन्तः, परन्तु सम्भाषणरूपेण वयं एतावत्पर्यन्तं न कृतवन्तः। अतः अयम् उद्यमः भवति, सम्भाषणं भवेत्, अस्माकं समूहे सम्भाषणं भवेत्। अत्र सामान्यतया भवन्तः सर्वे भवत्सु केचन छात्राः अभ्यासद्वारा अत्र इत्युक्ते अभ्यासान् अत्र भवन्तः प्रदर्शयिष्यन्ति अस्मिन् वर्गे। अतः विना विलम्बं प्रायशः वयम् अग्रे चरामः अस्मिन् सन्दर्भे। अत्र अष्ट प्रदर्शनानि अत्र भवन्ति। एकैकं वयं पश्यामः। अत्र प्रदर्शनमिति वदामश्चेत् नाटकरूपेण इत्युक्ते सम्भाषणरूपेण, तथा गीतरूपेण, तथा भाषणरूपेण च प्रदर्शनानि भवन्ति। एकवारं पश्यामः। यदि शक्यते वयमपि प्रतिस्पन्दनमपि किञ्चित् दद्मः, अनन्तरं तेषामपि उद्वेगः भवति। अतः एवं वयम् उक्त्वा वयम् अग्रे चरामः। प्रथमं भवति व्यक्तिगीतम् इति। हेमलता भगिनी गास्यति। सर्वेभ्यः नमस्कारः। गुरुभ्यो नमः। आटयेम संस्कृतं जगति सर्वमानवान्। आटयेम संस्कृतं जगति सर्वमानवान्। प्रापयेम भारतं सपदि परमवैभवम्, सपदि परमवैभवम्। आटयेम संस्कृतं जगति सर्वमानवान्। प्रापयेम भारतं सपदि परमवैभवम्, सपदि परमवैभवम्। पाठयेन संस्कृतम्। व्यक्तियोजकत्वमेव नायकत्वलक्षणम्। धर्मसेवकत्वमेव शास्त्रतत्त्वचिन्तनम्। व्यक्तियोजकत्वमेव नायकत्वलक्षणम्। धर्मसेवकत्वमेव शास्त्रतत्त्वचिन्तनम्। स्नेहशक्तिशीलशौर्य देशभक्तिभूषितम्। साधयेम शीघ्रमेव कार्यकर्तृमण्डलम्।
पाठयेन संस्कृतम् हिन्दुबन्धुमेलनेन सर्वरोगनाशनम् उच्च नीच जातिराज भेदभाववारणम् हिन्दुबन्धुमेलनेन सर्वरोगनाशनम् उच्च नीच जातिराज भेदभाववारणम् सामरस्य वर्धनेन शान्तिपूर्ण जीवनम् सामरस्य वर्धनेन शान्तिपूर्ण जीवनम् कालयोग्यमेतदेव मोक्षदायि दर्शनम् पाठयेन संस्कृतम् जीवनस्य लक्ष्यमेव राष्ट्रकर्म साधना संघशक्तिवर्धनाय दिव्य भव्य योजना जीवनस्य लक्ष्यमेव राष्ट्रकर्म साधना संघशक्तिवर्धनाय दिव्य भव्य योजना व्यक्तिरस्तु वर्तिकेति मामकीन भावना व्यक्तिरस्तु वर्तिकेति मामकीन भावना साधितासु माधवस्य विश्वविजय कामना पाठयेम संस्कृतम् जगति सर्वमानवान् प्रापयेम भारतं सपति परमवैभवम् पाठयेम संस्कृतं जगति सर्वमानवान् प्रापयेन भारतं सपति परमवैभवम् पाठयेन संस्कृतम्। धन्यवादः। धन्यवादः भगिनी। अग्रे चरामः। अग्रे लङ्घनं परम् औषधं लघुसम्भाषणं ललिता अंचल भगिन्योः मध्ये। नमः सर्वेभ्यः। गुरुभ्यो नमः। Here on this happy occasion, we are going to present a play called Langanam Parama Aushatam, which means fasting is the ultimate medicine. I am Lalita, will act as a patient, and Anshul Gupta will act as a doctor. Hope you all enjoy. Thank you. The play will start now. आगच्छतु उपविशतु। नमो नमः। का समस्या? कः क्लेशः? नमस्ते महोदया, उदरवेदना अस्ति। उदरवेदना अस्ति? कदा आरभ्य उदरवेदना? ह्यः सायङ्काले 7:00 आरभ्य भवनं च कृतवती। ह्यः किं खादितवती? ह्यः विभागार्थं गतवती। तत्र मृदुवदा, समोस, रसगोलं, जिलेबी, गार्जरस्य हल्वाम्, आम्रफलस्य पयोहिमं च किञ्चित् खादितवती। सर्वं भवती एव खादितवती वा? आं महोदया, किञ्चित् खादितवती। ओहो, भवती मधुमेहरोगी वा? न महोदया। आम् अस्तु। परिचारिका, बीपी तापमान परीक्षां करोतु। कृपया भवती शयनं करोतु। अस्तु महोदय। ज्वरम् अधिकमस्ति। अहं सूच्यौषधं ददामि। कृपया अगं गुलिकां ददातु महोदय। सूच्यौषधं मास्तु। ओहो, भीतिः मास्तु, अहं गुलिकां ददामि। भवत्याः अजीर्णम् अभवत्। दिनद्वयं निमित्तम् औषधं ददामि। किञ्चित् शिरोवेदना अपि अस्ति। श्वः किं खादिष्यामि? फलानि खादतु, अधिकं जलं पिबतु, द्रवाहारं खादतु, विश्रान्ति स्वीकरोतु च। सर्वं सम्यक् भविष्यति, चिन्ता मास्तु। धन्यवादः। इदानीम् अपि वेदना भवति। चिन्ता मास्तु। आहारविषये किञ्चित् जागृतिः आवश्यकम्। सर्वस्य अपि मितिः भवेत्। परश्वः पुनः आगच्छतु। अस्तु महोदय, धन्यवादः। परश्वः
आगमिष्यामि। भवती यत् उक्तवती अहम् आवश्यकम् अनुसरणं करोमि। कति रूप्यकाणि? कृपया स्वागतकार्येण पृच्छतु। धन्यवादः महोदय। राम राम। धन्यवादः। The moral of the story is Ranganam. परम औषधम्। Thank you all. For your patience listening. धन्यवादः। धन्यवादः। सम्यक् अस्ति। सम्भाषणं सम्यक् आसीत्। I feel it's very naturally it came out. That's what I feel. It's good attempt. Thank you. अग्रे मित्रमेलनसम्भाषणम् इति लघुसम्भाषणं वर्तते। तत्र पङ्कजवल्लिः कल्याणी भगिन्यौ प्रदर्शयतः। हरि ओम्। नमः सर्वेभ्यः। दिस् इस् लघु सम्भाषणम्। एतत् लघु मित्रमेलनसम्भाषणम् आवयोः सख्योः मध्ये भविष्यति। अद्यवधि आवाम् अपेक्षया परस्परम्। इदानीम् आवयोः दूरवाणी सम्भाषणम् अत्र स्थापयावः। अहं कल्याणी। हरि ओम् पङ्कजवल्ली महोदये, भवती कथमस्ति? गृहे सर्वे बान्धवाः सम्यक् सन्ति वा? इदानीं सर्वेषां मम नमस्कारान् ददातु। हरि ओम् कल्याणी महोदये, सुप्रभातम्। नमस्ते, सम्यक् अस्मि। भवती कथं भवति? एतेषु दिनेषु भवत्याः सम्भाषणम् एव नास्ति। किमर्थं भोः? ह्यः बहुवारं दूरवाण्याम् अहम् आह्वानं कृतवती, किन्तु भवती दूरवाणीं किमर्थं न उन्नीतवती? क्षम्यतां पङ्कजवल्ली, वयं सर्वे मम पुत्र्याः गृहं गतवन्तः। चिन्ता मास्तु कल्याणी महोदये। आवाभ्यां मध्ये आसन्न एकवर्षात् पूर्वतः स्नेहः आरब्धः अभवत्, परन्तु अद्य पर्यन्तम् आवां मेलितुं न शक्नुवः। भवती दशरोत्सवतः पूर्वत्वा भारतम् आगमिष्यति वा? तदा चेन्नैनगरम् आगमन अवकाशं प्राप्नोति वा? किञ्चित् उच्चैः वदतु कल्याणी। अस्तु भगिनि, न जाने। इदानीं सर्वत्र कोविड् रोगसङ्क्रमणं प्रसारयति, अतः भारतम् आगन्तुं किञ्चित् कष्टं भवति। आं भगिनी, कोविड् महामारी आरम्भतः सर्वदेशीयप्रबणं बहु दुर्लभम् अभवत्। पृथक्करणाः नियमाः अपि कठिनान् भवन्ति। तन्निमित्तं चिन्तयामि अहम्। भवती वार्तां श्रुतवती किम्? किं वार्ताम् इति वदतु, ज्ञातुम् इच्छामि। नवम्बर् मासात् आरभ्य भारतस्य अधिकारिकः विदेशगमनानि नियमेषु शैथिल्यम् आज्ञां दास्यति। सर्वे रोगनिरोधनं कृत्वा पृथक्करणेन विना भारतदेशे भ्रमणं कर्तुं शक्यते इति। हे भोः, एतत् बहु सम्यक् विषयः अस्ति। अहं निश्चयेन आगमनवर्षे भारतम् आगन्तुं निश्चयं प्रयत्नं करिष्यामि। उत्तमं। हे प्रिये, तदनन्तरम् अत्र किम्? अस्माकं भाषाप्रवेशकक्षायाम् अनेकानि मित्राणि सन्ति खलु। इदानीम् एकोन्नतविषयम् अहं वक्तुम् इच्छामि। आवयोः सम्भाषणं श्रुत्वा तानि मित्राणि किं चिन्तनं कुर्वन्ति? हे भोः, एतान् श्रुत्वा सर्वे वस्तुतः बहु सन्तुष्टः भवन्ति। अस्माकम् आचार्यस्य सम्यक् शिक्षेण कारणेन एतत् सम्भाषणं भवितुं शक्यते इति तान् वदिष्यन्ति। आं भवती साधुः वदति। इतः पूर्वम् अस्मभ्यं संस्कृतेन सम्भाषणं कर्तुं बहु कष्टम् अभवत्। आवयोः आचार्यस्य उत्तमया शिक्षया आवां सरलं सुलभं च भाषां कर्तुं शक्यते। हे प्रिये, एकः उत्तमः विचारः मम मनसि प्रकाशयति। कः विचारः इति वदतु, शीघ्रं वदतु। आवाम् आचार्येण सह एकं गूगल् समूहमेलनं मध्ये मेलितुं शक्नुमः वा? सः मेलनं विषये बहु उदितः अस्ति, अथवा तेन विना अन्य कः अस्माकम् आचरितुम् उत्तमः भवति? भवन्तं पृच्छावः वा?
आं पङ्कजवल्ली, भवती सत्यं वदति। एतत् सम्भाषणे एव तम् आह्वयावः खलु? अति उत्तमं। महोदय नमस्ते। नमस्ते, सर्वेभ्यः स्वागतम्। महोदय, भवान् कृपया इदानीं मेलितुं शक्नोति वा? अस्मभ्यं समूहमेलनं विषये कृपया प्राशासनं ददातु। आवयोः लघुसम्भाषणम् उचितं वा? किमपि दोषं भवितुं क्षम्यताम्। महोदय, भवतः अभिप्रायं किञ्चित् वदति चेत् अस्मभ्यं समीचीनं भवति। उत्तमम् उत्तमम्। अस्तु, चिन्ता नास्ति, वयम् एकवारम् एतादृशमेव एकवारं मेलयितुं प्रयतामहे। सम्यक्, परन्तु सम्भाषणं तु अति सम्यक् आसीत्। भवतः धन्यवादः। भवतः छात्राः भवितुम् अस्माकं भाग्ययोगः अस्ति। बहवः धन्यवादाः। धन्यवादः। अस्तु, सम्यक्। अस्तु, अग्रे विनयः इति विषयम् अधिकृत्य भाग्यलक्ष्मी भगिनी किञ्चित् वदेत्। तत्र अयं विषयः वाट्सप् सन्देश अनुवादः भवति इति तस्याः। अस्तु, एवं वयम् आरभामहे। नमो नमः। गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरः, गुरुसाक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सर्वेभ्यो नमो नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि, विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। नमस्ते शारदादेवी काश्मीरपुरवासिनि, त्वामहं प्रार्थये नित्यं विद्यादानं च देहि मे। अस्तु, सर्वेभ्यो नमो नमः। अहं किञ्चित् प्रयत्नं कृतवती। वाट्सप् मध्ये एकं पोस्ट् आगतवती। तस्य अनुवादं कर्तुं प्रयत्नं करोमि। अगर किञ्चित् दोषः अस्ति चेत् क्षम्यताम्। किञ्चित् वर्षपूर्वम् एकः सभ्यपुरुषः वेष्टिः अङ्गवस्त्रं च धरित्वा समुद्रतीरे उपविश्य भगवद्गीतां पठितवान्। तत्समये एकः युवकः आगत्य पृष्टवान्, महोदय, आधुनिककाले अपि भवान् भगवद्गीतां पठितवान्? इदानीं दिने वयम् अङ्गारगृहे आप्तवन्तः। भवान् गीतां, महाभारतं, रामायणं च लग्नवान्। एतानि पुस्तकानि पठनं कालहरणं भविष्यति इति। सभ्यपुरुषः पृष्टवान्, कुमारः, भवान् भगवद्गीतायां विषये किं जानाति इति। कुमारः वदति, अहं विक्रम साराभाई विज्ञान अन्वेषणं संस्थायाः छात्राः अस्मि। एतानि पुस्तकानि पठित्वा किं भविष्यति इति कुमारः उक्तवान्। सः सभ्यपुरुषः कुमारस्य वार्तां श्रुत्वा हसितवान्। तदा बृहत् एकं कारयानम् आगत्य तिष्ठति। सेवकान् आरक्षान् च अपि आगत्य कारयानस्य द्वारम् उद्घाटयन्ति। सः सभ्यपुरुषः तस्य याने उपविष्टवान्। तद्दृश्यं दृष्ट्वा कुमारः भ्रमितवान्। सः याने समीपे आगत्य शनैः पृष्टवान्, भवान् कः इति। सभ्यपुरुषः उक्तवान्, अहं विक्रम साराभाई अस्मि इति। सः कुमारः कोऽपि नास्ति, अस्माकं एपी अब्दुल कलाम महोदयः एव अस्ति। तदनन्तरं भवान् भगवद्गीतायां रामायणं महाभारतं च पुस्तकानि पठितवान्। भवान् स्वस्य जीवनकाले मांसभोजनं त्यक्तवान्। सः स्वस्य चरिते भगवद्गीता एकं विज्ञानम् इति लिखितवान्। धन्यवादः। उत्तमम् आसीत् महोदय भाग्यलक्ष्मी। अस्तु, अग्रे चरामः। अग्रे लघु गीतं भवति, मैत्रीं भजत इति गीतं चित्रा वासुदेवः प्रदर्श्य गायति। हरि ओम्। नमस्ते। हरि ओम्। नमः। Shall I sing? Yeah, you can go ahead. So, yeah.
थैंक यू। मैत्रीं भजत अखिल हृजेत्रीं मैत्रीं भजत अखिल हृजेत्रीम् आत्मवदेव परानपि पश्यत आत्मवदेव परानपि पश्यत युद्धं त्यजत स्पर्धां त्यजत युद्धं त्यजत स्पर्धां त्यजत त्यजत परेष्व क्रममः क्रमणम् त्यजत परेष्व क्रममः क्रमणम् मैत्रीं भजत अखिल हृजेत्रीं जननी पृथ्वी कामदुःखासे जननी पृथ्वी कामदुःखासे जनको देवः सकल दयाळो जनको देवः सकल दयाळो दाम्य ददाते दयत्वं जनता दाम्य दयत्वं जनता श्रेयो भूय सकल जनानां श्रेयो भूय सकल जनानां श्रेयो भूयात् सकल जनानां श्रेयो भूयात् सकल जनानां श्रेयो भूयात् सकल जनानां। धन्यवादः। सम्यक् आसीत् भगिनी, उत्तमं। यथा अहम् अन्यत्र श्रुतवान् तथैव आसीत् भवत्याः ध्वनिः। सम्यक्। So about the conversation between two travelers in a train, I'll start it now. अस्तु। सः रेलयात्री सम्भाषणम्। नमस्कारम्, अहं लता। भवान् नाम काः? नमस्कारं, मम नाम नीलेशः योगेशः मम नाम योगेशः। मेलनेन बहु सन्तोषः। अहं देहली दर्शनं कृत्वा गच्छामि। सुन्दरम्, अहं गतवर्षे देहली दर्शनं कृत्वा गतवान्। तत्र अहम् अतिविशालः रक्तदुर्गं च कुतुबमीनार दृष्टवान्। अहं तत्र कमलदेवालयः अतिसुन्दरः च विशालः अक्षरधाम मन्दिरम् अपि दृष्टवान्। त्वं जानाति क्व कमलदेवालयः बहवः जनानाम् उपासनास्थलं वर्तते। एतद् देवालयात् कोऽपि मूर्तिः न अस्ति, न किमपि धार्मिक अनुष्ठानं क्रियते। तत्र भिन्नभिन्नधर्माणां सम्बन्धितं पवित्रग्रन्थानां पाठं भवति। तस्य आकृतिः कमलसदृशः अस्ति। अस्मात् कारणात् तस्य नाम कमलदेवालयः अस्ति। त्वम् अपि निश्चितं तत् स्थले एकवारं गच्छतु। देहल्यां स्थितम् अत्यन्तं प्रेक्षणीयं प्रमुखं च स्थानम् एतत्। त्वं कुत्र गच्छसि? इदानीम् अहं कश्मीरं यात्रा कृत्वा गच्छामि। अतिसुन्दरं। काश्मीरम् अतिरमणीयस्थलम् अस्ति। वातावरणम् अतिशीतलः च स्वच्छः अस्ति। भारतात् उत्कृष्ट उद्यानः तत्र अस्ति। विशालः शान्तः च सौम्य दालसरोवरः अपि अस्ति। एतस्मिन् सरोवरे सुन्दरः नौकायाः तरन्ति।
तासां सेव्याफलम् अति प्रसिद्धम् अस्ति। अहम् अपि आगामिवर्षे तत्र यात्रा करिष्यामि। भवान् किं स्थानके अवतरति? अहं जम्मूस्थानके अवतरामि। अग्रिमजम्मूतः श्रीनगरः पर्यन्तं यात्रा अहं लोकयानेन करिष्यामि। अस्तु, मम स्थानकम् आगच्छसि। अहम् अत्र अवतरतु। भवन्तं मिलित्वा अहं सन्तुष्ट। मम शुभकामनाः। अस्तु, पुनः मिलामः। शुभकामना। यस्तु सञ्चरते देशान्, यस्तु सेवेत् पण्डितान्, तस्य विस्तारिता बुद्धिस्तैलबिन्दुरिवाम्। धन्यवादः आचार्य। धन्यवादः सर्वेभ्यः। धन्यवादः आचार्य। सम्यक्, बहु उत्तमम् आसीत्। लघुसम्भाषणं तथापि बहु उत्तमम् आसीत्। रैल् यात्रीमध्ये सम्भाषणमिति। अग्रिमं वर्तते जयतु संस्कृतम् इति लघुभाषणं हेमलता भगिन्या भवति। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी, विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुभ्यो नमः। सर्वेभ्यः नमस्कारः। प्रथमं मम स्वपरिचयतः आरम्भं करोमि। मम नाम हेमलता। अहं चेन्नैनगरे वसामि। संस्कृतभाषायाः प्रवेशकक्ष्याम् उत्तीर्णं प्राप्य इदानीं परिचयवर्गं गतवती। सम्भाषणार्थं भाषाप्रवेशापि योजयित्वा भवद्भिः सह पठामि। अहं लघुसम्भाषणं संस्कृते लिखितवती। दोषाः सन्ति चेत् क्षम्यतां कृपया। अद्यतन विजयदशमी महोत्सव दिनस्य सम्मेलनार्थं भवतां सर्वेषां मम शुभाशयान् निवेदयामि। एप्रिल् मासात् आरभ्य वयं सर्वे एतस्याः संस्कृतभाषायाः यात्रां भाषाप्रवेशस्य द्वारा कुर्मः। गुरुं विना वयं किमपि विषयं ज्ञातुं न शक्नुमः। गुरुः एव अस्माकं नेत्रे ज्ञानेन उद्घाटयति। विषयाः सर्वत्र सन्ति। पुस्तकात् एव विद्या न लभते। वयं गृहे उपविश्य अन्तर्जालात् अपि विवरणानि सर्वाणि स्वीकर्तुं शक्नुमः इति सर्वे ज्ञातवन्तः। परन्तु सन्देहः सन्ति चेत् गुरुः एव निवारणं करोति। तस्य कृते उत्तमशिक्षकः इदानीं वयं प्राप्नुमः। धन्यवादः अशोक महोदयः। अहं महान् सन्तोषः अस्मि। पूर्वम् अहम् अचिन्तयम् संस्कृतं सुलभं नास्ति, किञ्चित् कष्टम् एव इति। किन्तु इदानीं मम मनः परिवर्तनं कृतवती। महोदय, भवतः भाषाप्रवेशशिक्षणं बहु सम्यक् चलति। भवान् बहु परिश्रमेण एतां सेवां करोति। अस्मान् अस्याः भाषायाः द्वारा सन्मार्गे अपि नयति। भवतः समयम् अपि अस्मभ्यं ददाति। पुनः धन्यवादः महोदय। कथं वयं क्रयणं वा अन्यत् कार्यं वा अन्तर्जालेन सह कुर्मः। एवमेव संस्कृतम् अपि पठामः किल। पूर्वं संस्कृते तावत् ज्ञानं नास्ति। अधुना लघुवाक्ये लेखितुं श्लोकान् पठितुं शक्नोमि। गुरोः सहायेन मात्रं तत् साध्यम्। अस्माकं वर्गस्य कृते पुनः धन्यवादः महोदय। सर्वे अत्र उपविश्य किं प्रदिष्यते इति ज्ञातुम् इच्छन्ति किल। तदेव अहम् अपि चिन्तयामि। अहम् अपि जानामि अद्यतन कार्यक्रमे अस्माकं छात्राः किञ्चित् वक्तुं सिद्धाः भवन्ति। अद्य विजयदशमहोत्सवः प्रचलति। पुराणात् वयं जानीमः। एतस्मिन् दिने एव दुर्गादेवी महिषासुरं मारयितवती। श्रीरामः रावणं मारयितवान्। एतेषां नीतिः किम्? अस्माकं किं सूचयन्ति, बोधयन्ति च?
धर्मः अधर्मं जयति काले काले इति सत्यमेव खलु। सरस्वती देवी अस्मभ्यं ज्ञानं, लक्ष्मीः धनं, दुर्गादेवी धैर्यं च यच्छन्ति। एतस्मिन् दिने यत् किमपि वयम् आरम्भं कुर्मः तत् वर्धते। अतः देवीनां कृपया सर्वान् प्राप्तुं वयं प्रार्थयामः। एतस्मिन् शुभदिने वयं सर्वे एकां प्रतिज्ञां स्वीकुर्मः, संस्कृतस्य रक्षणं करणीयम् इति। तस्य कृते वयं सर्वे उपरि गत्वा एनां भाषां वर्धामहे। तदेव अस्माकं कर्तव्यं। जयतु संस्कृतं, जयतु भारतं। धन्यवादः। सम्यक् भगिनी, सम्यक् आसीत्। अस्तु, सम्यक् अभ्यासं कृतवती, सम्यक् उत्तमम्। अग्रे श्रीकृष्णः मम इष्टः इति लघु भाषणं मुरलीधरमहोदयेन क्रियते। नमो नमः सर्वेभ्यः। मम जन्मस्थानं वृन्दावनं। तदनुरूपेण मम मातापितरौ मम नाम मुरलीधरः स्थिरीकुरुतः। वृन्दावनं श्रीकृष्णस्य जन्मस्थानं लीलास्थलीश्च अस्ति। कृष्णनाम्नः अनेकाः परिभाषाः सन्ति, किन्तु मम मतानुसार सर्वापेक्षया भाजमानतम परिभाषा इदम् अस्ति। कर्षति इति कृष्णः, अर्थात यह आकर्षति सः कृष्णः। शैशवतः कृष्णे मम प्रीतिः श्रद्धाश्च आसीत्। विगत 5 वर्षतः सेवानिवर्तनम् उपरान्तः अहं श्रीकृष्णः सम्बन्धी ग्रन्थाः पठामि स्म। प्रायः ग्रन्थाः श्लोके प्रारूपे सन्ति। संस्कृत भाषायाः ज्ञानं विना तेभ्यः अर्थः, अभिप्रायः च स्पष्टं न भवति। यद्यपि तेषाम् अनुवादाः अन्तर्जाले अन्यासु भाषासु उपलब्धाः सन्ति, तद्यपि कञ्चित् ग्रन्थस्य मूलभाषायां पठनं भिन्नः अनुभवः, आनन्दश्च ददाति। इदमेव कारणेन अहं श्रीमन् अशोक महोदयस्य जालाधारित संस्कृत कक्षाः अग्रहये। अहम् आशावान् अस्मि तद् भाषा प्रवेश अध्ययन उपरान्तः संस्कृत भाषायां किञ्चित् अधिकाभिज्ञ भविष्यामि। अस्तु, पुनः विषये प्रत्यावर्तनं करोमि। श्रीकृष्णस्य गीतोपदेशः अद्भुतम् अमूल्यं च काव्यम् अस्ति। एतस्य वारं वारं पठनं प्रतिवारं नवज्ञानं वितरति। इदानीम् अहं किञ्चित् भगवद्गीतायाः श्लोकाः उद्धरामि। वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि, तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि। यथा जनाः जीर्णानि वस्त्राणि त्यजन्ति एवं नवानि वस्त्राणि गृह्णन्ति, तथैव वयं जीर्णानि शरीराणि त्यज नवानि देहानि आप्नामः चेद वयम् एतस्य श्लोकार्थस्य चिन्तनं कुर्मः, तद् मृत्योः भयं नश्यति। अन्यत् श्लोके श्रीकृष्णः स्वयमेव सर्वान् मानवान् आह्वयति, निमन्त्रयति च। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज, अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। श्रीकृष्णः
अस्मान् प्रबोधयति यदा त्वं सर्वधर्मान् परित्यज्य मम शरणम् आगमिष्यसि तदा अहं त्वां पापान् मोक्षयिष्यामि संशयं मा कुरु। ईदृशः दयालुः कृष्णः, ईदृशः मधुरं कृष्णः, अधरं मधुरं वदनं मधुरं नयनं मधुरं हसितं मधुरं हृदयं मधुरं गमनं मधुरं मधुराधिपतेरखिलं मधुरम्। कृष्ण नामस्य महिमा बहुग्रन्थेषु बहुश्लोकेषु कवयः वर्णयन्ति स्म। गौरांग महाप्रभु स्वरचित शिक्षाष्टके वर्णयति नाम्नामकारि बहुधा निज सर्वशक्तिस्तत्रार्पिता नियमितः स्मरणेन कालः एतादृशी तव कृपा भगवन् ममापि दुर्दैवम् ईदृशम् इहाजनिनानुरागः। हे कृष्णः हे ईश्वरः भवान् भवति नामसु भवतः सर्वशक्तिम् अर्पितम् अकरोत् एवं स्मरण हेतु समयम् अपि न स्थिरम् अकरोत्। भवान् ईदृशः कृपालुः तथापि अहं भवान् न स्मरामि इति मम दुर्भाग्यम्। O Krishna, you have incorporated all your powers in your different names and haven't even fixed any specific time to remember you, yet I am so unfortunate not to have been able to develop love for you and your names. Srimad Bhagavad Puranamasya दशमे स्कंधे वर्णित गोपी गीतः गोपीनां श्री कृष्णे प्रेमस्य पराकाष्ठा दर्शयति। अतति यद् भवान् अन्धिकाननं त्रुटिर्युगायते त्वाम् अपश्यताम् कुटिलकुन्तलं श्रीमुखं च ते जड उदीक्ष्यताम् पक्ष्मकृदृशाम्। I couldn't translate in Sanskrit this shloka, so with your kind permission, Ashok sir, I'll go ahead with English translation. Gopis say, "O our beloved Krishna, when in the daytime you go to the forest for cattle grazing, our every truti is around 1/3000th of a second, passes like a millennium, and when you return with lovely face and beautiful curly locks of hair, we feel like seeing you without blinking our eyes. At such times, we feel the Creator, Brahma, had been foolish to have given us blinking eyes." Simply wonderful, isn't it? Mama priya shlokanam सूचिः दीर्घा अस्ति, अतः इदानीम् अहं मम संबोधनस्य अन्ते श्री विल्वमङ्गलाचार्यः रचित गोविंद दामोदर स्तोत्रस्य कानि अत्यन्तः मधुराः श्लोकाः पठामि, or rather I'll sing. My singing is bad, but Lord Krishna will help you to bear with me. अग्रे कुरूणामथ पाण्डवानां दुःशासनेनाहृतवस्त्रकेशा कृष्णा तदाक्रोशदनन्यनाथा गोविन्द दामोदर माधवेति विक्रेतु कामाखिल गोपकन्या मुरारिपादार्पितचेत्तवृत्तिः दध्यादिकं मोहवशादवोचत् गोविन्द दामोदर माधवेति. All the gopis go out to sell curd, milk, but their minds are engrossed in Krishna. So instead of calling curd for sale, they call Hey Govind, Hey Damodar, Hey Madhav. Yashodaya गाढमूलूखलेन गोकण्ठपाशेन निबध्यमानः
पुरुरोदमन्दं नवनीत भोजी गोविन्द दामोदर माधवेति. Mom Yashoda tied Krishna to the grinding mortar with cow's neck rope. Krishna, the lover of butter, whimpers, Hey Govind, Hey Damodar, Hey Madhav. Shri Krishna Govinda Hare Murare, He Nath Narayana Vasudeva. Jivve pivasva mratameta Govinda Damodara Madhaveti. O my tongue, please keep on tasting and drinking the nectar of Krishna's names. Hey Govinda, Hey Murare, Hey Vasudeva, Hey Govinda, Hey Damodar, Hey Madhava. Antatah Charamatah Sukhavasthane Tvidameva Saram Dukhavasane Tvidameva Geyam Dehavasane Tvidameva Japyam Govinda Damodara Madhaveti. The gist, the conclusion of all the happiness is this only. In the times of sorrows, only this is worth singing, and at the time of leaving this body, this only is to be chanted, and that is Hey Govind, Hey Damodar, Hey Madhav. Dhanyavadah. Dhanyavadah. Yes, बहु सम्यक् आसीत् महोदय. तत्र अर्थविवरणं पुनः श्लोक उच्चारणं पुनः अर्थविवरणं तत् सम्यक् आगतं. धन्यवादः. अत्र केपि समयं दृष्टवन्तः वा? इदानीं 5:00 अभवत्. So anybody noticed it's 5 o'clock? वयं न जानीमः कथं एतावत् पर्यन्तं गतम् इति. एतत् सर्वमपि साध्यम् अभवत् केवलं भवताम् अभ्यासद्वारा एव. So एतत् सर्वं श्रुत्वा मम मनसि आनन्दः अपि भवति. अस्तु, मम प्रयत्नः सफलः जातः इति. अस्तु, बहु सम्यक्. सो एतादृशमेव अध्ययनेन वयम् एतादृश अभ्यासः अपि अस्माभिः करणीयः भवति. यदि एतादृशः अभ्यासः भवति तदानीमेव तस्य उत्तम अनुकूलः अध्ययनस्य उत्तम अनुकूलः अपि भवति. सो एका कथा नास्ति, लघुविषयम् उक्त्वा समापयामि. यदि वयं एकोपि अस्ति इति चिन्तयामः, एकोपि जनः अस्ति, सः गदां ज्ञातुम् इच्छति. सो ही likes to learn the गदा fight. सः गदायुद्धं ज्ञातुम् इच्छति. सः किं करोति? प्रतिदिनं पुस्तकानि क्रीत्वा गदायुद्धं कथं करणीयम् इति पठति. पुनः सर्वत्र प्रश्नं पृष्ट्वा पुनः कथं युद्धं करणीयं, कथं गदायाः स्थापनं कथं, तस्य गदायाः ग्रहणं कथं करणीयं, तर्हि कथं शत्रुं वयं ताडयामः, एतत् सर्वं पुस्तकद्वारा एव सः पठति स्म. अस्तु, अनन्तरं तस्य सम्पूर्णज्ञानम् इदानीम् अस्ति. गदायुद्धं कथं करणीयम् इति तस्य सम्पूर्णज्ञानम् अभवत्. परन्तु इदानीं साक्षात् युद्धकालः आगतः अस्ति. युद्धकालं प्रति गतवान्. तदानीं तेन गदायाः उन्नयनमपि कर्तुं तस्य शक्तिः न आसीत्. किं कारणं? परन्तु सः गदायुद्धं कथं करणीयम् इति तत् सर्वं सः ज्ञातवान्, सः जानाति. परन्तु युद्धसमये तस्य शक्तिः एव नासीत् गदायाः उन्नयनाय. किमर्थं? सः केवलं पुस्तक अभ्यासम् एव सः कृतवान्. सर्वत्र पठति, पृच्छति, तथा गदायुद्धस्य ज्ञानं प्राप्तवान्. परन्तु सः कदापि
साक्षात् गदाम् उन्नीय युद्धं न कृतवान्. ओके, तथैव अत्रापि संस्कृत अध्ययनमपि तथैव भवति. यदि पुस्तकाभ्यासनं श्लोकपठनं तत्सर्वं सम्यक् आवश्यकम् अत्यावश्यकम् एव, परन्तु सम्पूर्णवास्तविक भाषायाः ज्ञानार्थं यदि भाष्यते तदानीं तस्य उत्तमलाभः अस्माभ्यं भवति. अतः यदि शक्यते एतादृशलघुसम्भाषणम् अभ्यासमपि वयं कुर्मः. न केवलम् अभ्यासं, न केवलं लेखनं, न केवलं भाषणं, न केवलं सम्भाषणं, न केवलं पठनं. तस्मादपि अस्माकं चिन्तनमपि यदि संस्कृतेन भवति तदानीं तस्य संस्कृत सम्पूर्णज्ञानं वयं प्राप्तुं शक्नुमः. चिन्तनम् इत्युक्ते कथं? यदि भवन्तः कुत्रापि आपणं गच्छन्ति, आपणे नाणकानि विक्रयकः ददाति. नाणकगणनमपि संस्कृतेन वयं कर्तुं शक्नुमः. 1, 2, 3, 4, 5 इत्येवं. तथैव इदानीं भवन्तः विपणीं गतवन्तः, विपणौ तत्र किमपि क्रीत्वा आगच्छन्ति. तदानीं किं चिन्तयन्ति? आम्, इदानीम् अहं गृहं गच्छामि, तत्र मम माता आगमिष्यति, गृहम् आगमिष्यति, तया सह लघुसम्भाषणं करोमि, अनन्तरं पुनः किञ्चित् पाकं करोमि, अनन्तरं मिलित्वा खादामः. सो एतत् सर्वं भवन्तः इत्युक्ते वयं सर्वे अपि अस्माकं प्रादेशिकभाषासु वयं चिन्तयामः. तदपेक्षया यदि संस्कृतेन चिन्तयितुं वयं प्रयत्नं कुर्मः तदानीं नूतनशब्दानाम् अपि ग्रहणं भवति. तथैव संस्कृतं सरलरूपेण संस्कृत अभ्यासः अपि भवति. तन्निमित्तं पृथक्तया समयः अपि न दातव्यः भवति. So without making any effort, whatever you think in your own language, okay, I'll go to home, I'll meet my mom and I'll speak to her sometime, and then I will make a food and I will eat together and I will sleep. So that's the plan you make when you're coming back from a market. The same thing if you are able to make it through Sanskritam, if you can think, tadanim bhavati cooking किम् इति वदामः संस्कृतभाषया. अस्तु पचति, पाकं करोमि, अस्तु माता आगमिष्यति. सो एतादृश नूतनक्रियापदानां ज्ञानं भवति, तथैव नूतनशब्दानामपि ज्ञानं भवति, संस्कृतस्य अपि अभ्यासः भवति. सो अतः न केवलं एषा भाषा लेखने पठने न स्यात्, तदपेक्षया सम्भाषणे अपि भवतु, तथैव चिन्तने अपि एषा भाषा भवतु. किमर्थम् इत्युक्ते भारतदेशस्य द्वे प्रतिष्ठे स्तः. एकं संस्कृतम्, अपरा संस्कृतिः. सो अत्र संस्कृतिः श्रेष्ठा भवति भारतदेशस्य, तथैव संस्कृतभाषा अपि श्रेष्ठा भवति भारतदेशस्य. अतः यत्किमपि ज्ञानं भवति तत्सर्वं पुरातनकाले संस्कृतेनैव आसीत्. इदानीं वस्तुतः तस्य अनुवादः अन्यत्र भवति, परन्तु यदि यत्किमपि वयं मूलभाषाद्वारा एव यदि वयं पठामः तस्य सम्पूर्णभावः अस्माभिः अवगन्तुं शक्यते. अतः संस्कृतज्ञानम् आवश्यकं भवति. यदि कोऽपि पृच्छति संस्कृते किम् अस्ति, भवन्तः प्रतिप्रष्टुं शक्नुवन्ति संस्कृते किं नास्ति इति. तादृशविशालज्ञानं तत्र संस्कृते वर्तते. सो इदानीं वयं प्रथमसोपाने भवामः, परन्तु अस्माकं लक्ष्यं तु संस्कृतद्वारा ज्ञानप्राप्नम् इति भवतु. एवं वयं चिन्तयित्वा अद्यतन कार्यक्रमस्य अन्ते वयं भवामः. अत्र कोऽपि चिन्तयन्ति वा, यदि अहं किञ्चित् कष्टम् अनुभूतवान् अत्र अस्य सम्पूर्णकार्यक्रमस्य अवगमने अहं कष्टम् अनुभूतवान् अथवा अनुभूतवती इति कोऽपि अथवा कापि अस्ति वा? So anybody is there that I could not understand the conversations happened on this entire event? Okay, so basically, is anybody there here that I could not understand what people spoke or what people presented in their simple Sanskrit?
Okay, so I get mixed comments, but still there are certain things we could not understand. That's what I get, but it is fine actually. We will have recording, we can go and understand that. But at this point, if you are able to understand at least 60% or 70%, or at least what is the intention is expressed by the speakers, I think that is very good job you all actually have achieved. That's because as a presenter you are able to convey or express your meaning with your simple Sanskrit for up to 60%. That's really great. And similarly, as a listener, you are able to understand what others are actually talking. So if you are able to achieve that without any issue, if you are able to do this at ease, then that means we are really going at the right path. Okay, hope that is our checkpoint always. So when you present, you should be able to present what you think, and similarly when you listen, you should be able to listen what you should be able to understand what others are actually presenting. Okay, that's the main purpose of any language, and if you are able to do that for Sanskrit, then that means our basic purpose is satisfied. Okay, so basically we will try to have the similar thing going forward also. Maybe not like this longer, but we will see how quickly we can have, in what form we can see that actually. Okay, with that, only one my request is wherever is possible, you try to use the language like a counting. As I said, you can just count the money in Sanskrit. Let's try it out and see. You might even forget count. Maybe you can count first time in your local, whatever the way you are already familiar with. But additionally, you can spend extra 1 minute just to count on the new language Sanskrit. And similarly, whenever you think something, you try to think in Sanskrit and see. So that would definitely give very much good progress on your overall learning. Okay, that's the way. If you have people to speak with you, you can always speak. If you don't have speak, just transform your mind to think in that language. That's the easiest way you can actually get familiar of more fluency in that language. And that's when you actually get you just get scarcity of lot of words, and you will immediately look up into the dictionary and find the new words and use it. And of course, whether it's right or wrong, that's a different thing, but you need to first make an attempt to do that. Okay, with that, we came to the end, and maybe if you have any feedback or anything which we need to improve on these sessions, or if you have got any other ideas, please post it on Telegram. We can definitely think about that. Pankajavalli madam wants to say some shlokas. We will listen that, and we will go over that as short Patami Sanskrit Nitya shloka, and we will end the session with that. हरि ओम महोदय, बहवः धन्यवादाः, सर्वेभ्यः स्वागतम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुश्चाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव। असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय। ओम शांति शांति शांति। धन्यवाद आचार्य। So I will just go ahead read out this shloka. If possible, you can actually recite after me, and we will end the session with that. Maybe I can unmute any one of you. You can actually recite along with me after me, and others can actually recite along with that. So Pankajavalli madam, will you be available? Yeah, you just recite after me, and along with you, others can also recite on their own. Patami Sanskritam Nityam. पठामि संस्कृतं नित्यं Vadami Sanskritam Sada. वदामि संस्कृतं सदा Dhyayami Sanskritam Samyak.
ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तौ संस्कृतस्य सदा भक्तौ वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये आत्मानम् आहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् अस्तु धन्यवादः. So maybe if possible you can just recite them every day. So the idea is that when you recite again and again, the thoughts on this particular shloka will get impressed on your mind and you start doing the same. You start reflecting the same thing in your actions as well. And that's how all the shlokas and mini shlokas work that way. So when you recite a shloka again and again, whatever is given in that shloka, you start behaving in that particular manner because it automatically influences you in that way, and you start behaving in that particular way, and it automatically gets you another habit of doing something else. So that way, if possible, you can just read this shloka every day. So that gets you familiar with the language and it gives more interest on the language also. So with that, we will end the today's session, and we will as usual meet the next session in the next week. ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्. ॐ शान्ति शान्ति शान्तिः. Yeah, that's all for today. Thank you all for watching this video. Hope you have enjoyed these conversations among the students. If you have any queries or if you want to interact with the teachers or students, please log into forum.sanskrit.today, or you can even join our Telegram group. You can find the link of the Telegram group from the course page, and subscribe to this channel Sanskrit.today to watch more videos like this, and share this video with your friends and interested people or group, and make use of the comment section below the video if you have any suggestions or feedback about this session or the series, and finally click on the like button. Thank you all for watching this video. Let us meet in the next session. Dhanyawadaha.